न दिवो दिवो न दिवशिषुं शिशुं दिवो न दिवशिषुं दिवशिषुं शिशुं दिवो दिवशिषुं शिशुमिति शिशुं मर्मृज्यन्ते दिवे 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 मर्मृज्यन्ते मर्मृज्यन्ते दिवे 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 दिव इति दिवे दिवे बोधद्यद्यद्बोधद्बोधद्यन्मा भायद्बोधद्बोधद्यन्वा यद्वा भायद्यन्वा हरिभ्यां हरिभ्यां भायद्यन्वा हरिभ्यां वा हरिभ्यां हरिभ्यां वा हरिभ्यां कुमारः कुमारो हरिभ्यां वा हरिभ्यां कुमारः हरिभ्यां कुमारः कुमारो हरिभ्यां हरिभ्यां कुमारस्ताः देव्यः कुमारो हरिभ्यां हरिभ्यां कुमारस्ताः देव्यः हरिभ्यामिति हरिभ्यां कुमारस्ताः देव्यः कुमारः कुमारस्ताः देव्यः साः देव्य इति साः देव्यः अच्छाननाच्छाच्छानहूतो हूतो नाच्छाच्छानहूतः न हूतो हूतो न हूत उदुद्धूतो न हूत उत हूत उदुद्धूतो हूत उदारमरमुद्धूतो हूत उदारम् उदारमरमुदारम् अरमित्यारम् उत दत्यात्योतो दत्यायाजतायाजतात्योतो दत्यायाजता त्यायाजतायाजतात्यात्यायाजता हरे हरे दतात्यात्यायाजता हरे जता हरे हरे जतायाजता हरे कुमारात् कुमारात् हरे जतायाजता हरे कुमारात् हरे कुमारात् कुमारात् हरे हरे कुमारात् साह देव्यात् कुमारात् हरे हरे कुमारात् साह देव्यात् हरे इति हरे कुमारात् साह देव्यात् कुमारात् साह देव्यात् इति साह देव्यात् प्रजाता सद्यः सद्यः प्रयाता प्रयाता सद्य आदादे ददा सद्यः प्रयाता प्रयाता सद्य आदादे प्रयते प्रयाता सद्य आदादे ददा सद्यः सद्य आदादे आदादे ददइते ददे एष वां वामेष एष वां देवो देवो वामेष वां देवो वां देवो देवो वां वां देवावश्विनाश्विना देवो वां वां देवावश्विना देवावश्विनाश्विना देवो देवावश्विना कुमारः कुमारोश्विना देवो देवो देवावश्विना कुमारः अश्विना कुमारः कुमारोश्विनाश्विना कुमारः साह देव्यः कुमारोश्विनाश्विना कुमारः साह देव्यः कुमारस्साह देव्यः कुमारः कुमारस्साह देव्यः साह देव्य इति साह देव्यः दीर्घायोरस्त्वस्तु दीर्घायुर्दीर्घायोरस्तु सोमाकः सोमाकोऽस्तु दीर्घायुर्दीर्घायोरस्तु सोमाकः दीर्घायुरिति दीर्घ आयुः अस्तु सोमाकः सोमाकोऽस्त्वस्तु सोमाकः सोमाक इति सोमाकः तै युवं युवन्तं तै युवं देवो देवो युवन्तं तै युवं देवो युवं देवो देवो युवं युवं देवावश्विनाश्विना देवो युवं युवं देवावश्विना देवावश्विनाश्विना देवो देवावश्विना कुमारं कुमारमश्विना देवो देवावश्विना कुमारम् अश्विना कुमारं कुमारमश्विनाश्विना कुमारं साह देव्यं कुमारमश्विनाश्विना कुमारं साह देव्यं कुमारं साह देव्यं कुमारं कुमारं साह देव्यमिति साह देव्यं दीर्घायोषं कृणोतन कृणोतन दीर्घायोषं दीर्घायोषं कृणोतन दीर्घायोषमिति दीर्घ आयुषम् कृणोतनेति कृणोतन अग्नेनया सुपथाराये अस्मान् विश्वानि देववयुनानि विद्वान् युयोध्या अस्मज्जोहराणमेनो भूयिष्ठान्तेन मा उक्तिं विधेम।
निशासादधृतव्रातो वरुणः पस्त्या आस्वा साम्राज्याय सुक्रतुः हरिः ओम् यो वेदादो स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः।